गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नोतिभिः सेदसादनम्। ॐ श्रीमहागणपतये नमः। श्रीव्यास उवाच। कथं नाम्नां सहस्रं स्वं गणेश उपदिष्टवान् शिवायैतन्ममाचक्ष्वा लोकानुग्रहतत्परा। ब्रह्मोवाच। देव एवं पुराराते पुरत्रयजयोद्यमे अनर्चनाद्गणेशस्य जातो विघ्ना पुनः किल। मनसा स विनिर्धाय ततस्तद्विघ्नकारणम् महागणपतिं भक्त्या समभ्यर्च्य यथाविधि विघ्नप्रशमनोपायम् अपृच्छदपराजितः। सन्तुष्टः पूजया शम्भो महागणपतिः स्वयं सर्वविघ्नैकहरणं सर्वकामबलप्रदम्। ततस्तस्मै सर्वनाम्नां सहस्रमिदमब्रवीत्। ॐ गणेशरो गणक्रीडा गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्ड गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्ण विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्ध विघ्नराजो गजाननः भीमप्रमोद आमोद सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भु लम्बकर्णो महाबलः नन्दनो लम्बडो भीरो मेघनादो गणञ्जयः विनायको विरूपाक्षो धीरशूरो वरप्रदः महागणपतिर्बुद्धिप्रियक्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो गणाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धप्रियः सिद्धिपदे सिद्धः सिद्धिविनायकः अविघ्नस्तम्बुरः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्र शालकः संमितो मितः कूष्माण्डसामसम्भूति दुर्जयो धूर्जयो जयः भूपतिर्भुवनेशानो भूतानां पतिरव्ययः विश्वकर्ता विश्वमुख विश्वरूपो निधिर्गृणिः कविः कवीनामृषभ ब्रह्मण्यो ब्रह्मणस्पतिः ज्येष्ठराजो निधिपति निधिप्रियपतिप्रियः हिरण्मयपुरान्धस्त सूर्यमण्डलमध्यगः कराहदिध्वस्तसिन्धु सलिलः पूषदन्तभिदे उमाङ्गकेली कुतुकी मुक्तिदः कुलपालनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहददैत्यश्री पादाहतिजितक्षितिः सद्यो जातः स्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणीनादप्रतिष्ठितः। सुरूपसर्वनेत्रादिवासो वीरासनाश्रयः। पीताम्बरखण्डरद खण्डेन्दुकृतशेखरः। चित्राङ्गश्यामदशनो बालचन्द्रश्चतुर्भुजः। योगाधिपस्तारकस्त पुरुषो गजकर्णकः। गणाधिराजो विजयस्थिरो गजपतिध्वजी। देवदेव स्मर प्राणदीपको वायुकीलकः। विपश्चिद्वरदो नादो नादभिन्नबलाहकः। वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः। इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः। शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभूः। शम्भुतेजा शिवा शोकहारी गौरी सुखावहः। उमाङ्गमलजो गौरी तेजो भूसुर्धुनी भवः। यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः। सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्सृतिः। ब्रह्माण्डकुम्भश्चिद्व्योमभालसन्त्यशिरोरुहः। जगज्जन्मलयोन्मेषनिमेषोऽग्र्यर्कसोमदृक्। गिरीन्द्रैर्करदो धर्माद्धर्मोष्ठः सामबृंहितः। ग्रहर्षदशनो वाणी जिह्वो वासवनासिकः। कुलाचलांस सोमार्कखण्डो रुद्रशिरोधरः। नदीनदभुजः सर्पाङ्गुलीकस्तारकानकः। भ्रूमध्यसंस्थितिकरो ब्रह्मविद्यामतोत्कटः। व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्णवोदरः। कुक्षिस्तयक्षगन्धर्व रक्षकिन्नरमानुषः। पृथ्वीकटिसृष्टिलिङ्ग शैलोरुर्दस्रजानुगः। पातालजङ्गो मुनिपात् कालाङ्गुष्ठस्त्रयीतनुः। ज्योतिर्मण्डललाङ्गूल हृदयालाननिश्चलः। हृत्पद्मकर्णिकाशाली वियत्केलिसरोवरः। सद्भक्तध्याननिगड पूजा वारी निवारितः। प्रतापी कश्यपसुत गणपो विष्टपीबली। यशस्वी धार्मिकस्वोजा प्रथमः प्रथमेश्वरः। चिन्तामणिद्वीपपति कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थ रत्नसिंहासनाश्रयः। तीव्राशिरोधृतपद यालिनी मौलिलालितः। नन्दानन्दितपीठश्री भोगदाभूषिदासनः। सकामदायिनी पीठ स्फुरदुग्रासनाश्रयः। तेजोवती शिरोरत्नं सत्यानित्यावतंसितः। सविघ्ननाशिनी पीठ सर्वशक्त्यम्बुजाश्रयः। गिरिपद्मासनाधार वन्यधामत्रयाश्रयः। उन्नतप्रपदो गूढगुल्फसंवृत्तपार्ष्णिकः। पीनजङ्गसृष्टजानो स्थूलोरुः प्रोन्नमत्कटिः। निम्ननाभिस्थूलकुक्षि पीनवक्षा बृहद्भुजः। पीनस्कन्दकम्बुकण्ड लम्बोष्ठो लम्बनासिकः। भग्नवामररस्तुङ्ग सव्यदन्तो महाहनुः। ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः। स्तम्बकाकारतुम्बाग्र रत्नमौलिर्निरङ्कुशः। सर्पहारकटीसूत्र सर्पयज्ञोपवीतवान्। सर्पकोडीरकटक सर्पग्रैवेयकाङ्गदः। सर्पकक्ष्योदराबन्द सर्पराजोत्तरीयकः। रक्तो रक्ताम्बरधर रत्नमाल्यविभूषणः। रक्तेक्षणो रक्तकर रक्तताल्लोष्ठपल्लवः। श्वेतश्वेताम्बरधर श्वेतमाल्यविभूषणः। श्वेतादपत्ररुचिर श्वेतचामरवीजितः। सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः। सर्वाभरणशोभाढ्य सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्य सर्वकारणकारणम्। सर्वदैककरः शार्ङ्गे बीजाभूरि गदाधरः। इक्षुचापधरः शूले चक्रपाणिः सरोजभृद्। पाशीकृतोत्पलशाली मञ्जरीभृत्स्वदन्तभृद्। कल्पवल्लीधरो विश्वा भयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः। पूर्णपात्रीकम्बुधर विधृताळिसमुद्गकः। माधुलिङ्गधरश्चूलकलिकाभृत्कुठारवान्। पुष्करस्तः स्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथ विनायकरतिप्रियः। महालक्ष्मी प्रियतम सिद्धलक्ष्मी मनोरमः। रमा रमेश पूर्वाङ्ग दक्षिणो मा महेश्वरः। महीवराह वामाङ्ग हृदिकन्दर्पपश्चिमः। आमोदमोदजनन सप्रमोदप्रमोदनः। समेदितसमृद्धश्री वृद्धिसिद्धिप्रवर्तकः। दत्तसौमुख्यसुमुख कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्घ्रे कृत्तदौर्मुख्यदुर्मुखः। विघ्नसम्पल्लवोपघ्न सेव्यो निद्रमदद्रवः। विघ्नकृन्विघ्नचरण द्राविणी शक्तिसत्कृतः। तीव्रा प्रसन्ननयन ज्वालिनी पालितैकदृग्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः। कामिनी कान्तवक्त्रश्री अधिष्ठितवसुन्दरः। वसुन्धरामदोन्नद्ध महाशङ्गनिधिप्रभुः। नमद्वसुमती मौळी महापद्मनिधिप्रभुः। सर्वसद्गुरुसंसेव्य शोधिष्केशहृदाश्रयः। ईशानमूर्धा देवेन्द्रशिखा पवननन्दनः। अग्रप्रत्यग्रनयन दिव्यास्त्राणां प्रयोगविद्। ऐरावदादि सर्वाशा वारणावरणप्रियः। वज्राद्यस्त्रपरिवार गणचण्डसमाश्रयः। जया जय परिवार विजया विजयावहः। अजितार्चितपादाब्ज नित्या नित्यावतंसितः। विलासिनीकृतोल्लास शौण्डी सौन्दर्यमण्डितः। आनन्दानन्दसुखद सुमङ्गलसुमङ्गलः। इच्छाशक्तिज्ञानशक्ति क्रियाशक्तिनिषेवितः। सुभगा संसृतपद ललिता ललिताश्रयः। कामिनी कामनः काममालिनी केलिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुर्गुप्तपदो वाचा सिद्धो वागीश्वरीपतिः। नളിनी कामुको वामा रामो ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्ज पुंबीजस्तुङ्गशक्तिकः। विश्वादिजननत्राण स्वाहा शक्तिसकीलकः। अमृताब्धिकृतावास मधघूर्णितलोचनः। उच्छिष्टगण उच्छिष्ट गणेशो गणनायकः। सार्वकालिक संसिद्धि नित्यशैवो दिगम्बरः। अनपायो नन्ददृष्टि अप्रमेयो जरामरः। अनाविलो प्रतिरतो ह्यच्युतो मृतमक्षरम्। अप्रतर्क्योऽक्षयो जय्यो नाधारो नामयो मलः। अमोघसिद्धिरद्वैतम् अघोरो प्रमिताननः। अनाकारोऽब्धिभूम्यग्नि बलग्नो व्यक्तलक्षणः। आधारपीठ आधार आधारादेयवर्जितः। आगुकेतन आशा पूरक आगुमहारथः। इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः। इक्षुचापादिरेखश्री इक्षुचापनिषेवितः। इन्द्रगोपसमानश्री इन्द्रनीलसमद्युतिः। इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः। इत्मप्रिय इडाभाग इराधामेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानः सुत ईतिः। ईषणात्रयकल्पान्त ईहा मात्रविवर्जितः। उपेन्द्र उडुबृन्मौळि उण्डेरकबलिप्रियः। उन्नतानन उत्तुङ्ग उदारत्रिदशाग्रणीः। ऊर्जस्वानूष्मलमद ऊहापोहदुरासदः। ऋग्यजुस्सामसम्भूति ऋद्धिसिद्धिप्रवर्तकः। ऋजुचित्तैकसुलभ ऋणत्रयविमोचकः। लुब्धविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषां। लुप्तश्रेर्विमुखार्चानां लूता विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एचिदाखिलदैत्यश्री एचिदाखिलसंश्रयः। ऐश्वर्यनिधिरैश्वर्यम् ऐहिकामुष्मिकप्रदः। ऐरं मदसमोन्मेषम् ऐरावतनिभाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्य धुर्य औन्नत्यनिःस्वनः। अङ्कुशः सुरनागानाम् अङ्कुशः सुरविद्विषाम्। असमस्तविसर्गान्तपदेषु परिकीर्तितः। कमण्डलधरः कल्प कवर्दी कलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बगोलकाकार कूष्माण्डगणनायकः। कारुण्यदेहः कपिल कथकः कडिसूत्रभृत्। गर्वगड्गप्रियगड्ग खान्दान्तस्तघनिर्मलः। गड्वाङ्गशृङ्गनिलय खड्वाङ्गी गदुरासदः। गुणाढ्यो गहनो गस्तो गद्यपद्यसुधार्णवः। गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः। गुह्याचाररथो गुह्यो गुह्यागमनिरूपितः। गुहाशयो गुहाब्धिस्थ गुरुगम्यो गुरोर्गुरुः। गण्डा गर्गरिकामाले घटकुम्भो घटोदरः। चण्डश्चण्डेश्वरः सुहृद् चण्डेशश्चण्डविक्रमः। चराचरपतिश्चिन्दा मणिचर्वणलालसः। छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यश्छन्दविग्रहः। जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः। जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः। जलज्जल्लोल्लसद्धान जङ्गारिभ्रमराकुलः। टङ्गारस्पारसम्राव टङ्गारिमणिनूपुरः। तद्वयी पल्लवान्तस्त सर्वमन्त्रैकसिद्धितः। डिण्डिमुण्डो डाकिनीश डामरो डिण्डिमप्रियः। ढक्कानिनादमुदित डौको ढुण्डिविनायकः। तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः। तारकान्तरसंस्थान तारकस्तारकान्तकः। स्थाणुस्ताणुप्रियस्थादा स्थावरं जङ्गमं जगद्। दक्षयज्ञप्रमथनो दाता दानवमोहनः। दयावान् दिव्यविभव दण्डभृद्दण्डनायकः। दन्तप्रभिन्ना भ्रमालो दैत्यवारणवारणः। दंष्ट्रालग्नातिभगड देवार्थमृगजाकृतिः। धनधान्यपधिर्धन्यो धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः। नन्दो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्या नित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदम्। परात्परः पशुपति पशुपाशविमोचकः। पूर्णानन्दः परानन्द पुराणपुरुषोत्तमः। पद्मप्रसन्ननयन प्रणताज्ञानमोचनः। प्रमाणप्रत्ययातीत प्रणतार्तिनिवारणः। फलहस्तफणिपति फेत्कारः पाणितप्रियः। बाणार्चिताङ्घ्रियुगल बालकेलिकुतूहली। ब्रह्म ब्रह्मार्चितपद ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। बृहन्नादाग्रजीकारो ब्रह्माण्डावलिमेघलः। भ्रूक्षेपदत्तलक्ष्मीक भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदादा भ्रूमध्यगोचरः। मन्द्रो मन्द्रपतिर्मन्द्रे मदमत्तमनोरमः। मेघलावान् मन्दगदे मतिमत्कमलेक्षणः। महाबलो महावीर्यो महाप्राणो महामनाः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्ष्यं लक्ष्यप्रदो लक्ष्यो। लयस्थो लड्डुकप्रियः। लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः। वरेण्यो वन्यवदन वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षु विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्रिवज्रनिवारणः। विश्वबन्धनविष्कम्भ धारो विश्वेश्वरप्रभुः। शब्दब्रह्मशमप्राप्य शम्भुशक्तिगणेश्वरः। शास्ताशिखाग्रनिलय शरण्यशिखरीश्वरः। षड्ऋतुकुसुमस्रग्वी षडाधारषडक्षरः। संसारवैद्य सर्वज्ञ सर्वभेषजभेषजम्। सृष्टिस्थितिलयक्रीडा सुरकुञ्जरभेदनः। सिन्दूरितमहाकुम्भ सदसद्व्यक्तिदायकः। साक्षी समुद्रमदन स्वसंवेद्य स्वदक्षिणः। स्वतन्त्रसत्यसङ्कल्प सामगानरदः सुखी। हंसो अस्तिपिशाचीशो हवनं हव्यकव्यभुग्। हव्यो हुतप्रियो हर्षो हृल्लेखमन्त्रमध्यगः। क्षेत्राधिपक्षमाभर्ता क्षमा परपरायणः। क्षिप्रक्षेमकरक्षेमानन्दक्षोणीसुरद्रुमः। धर्मप्रदोऽर्थदः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। आदिरूपकरो वीरः श्रीप्रदो विजयप्रदः। सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः। मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखभञ्जनकारकः। लवसृडिः कलाकाष्ठा निमेषस्तत्परक्षणः। घडीमुहूर्तं प्रकरो दिवानक्तमहर्निशम्। पक्षो मासोऽयनं वर्षं युगं कल्पो महालयः। राशिस्तारातिथिर्योगो वारः करणमंशकम्। लग्नं होरा कालचक्रं मेरुः सप्तर्षयो ध्रुवः। राहुर्मन्दकविर्जीव बुधो भौमशशीरविः। कालसृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत्। भूरावोऽग्निर्मरुद्व्योम अङ्कृतिः प्रकृतिः पुमान्। ब्रह्मा विष्णुशिवो रुद्र ईशशक्ति सदाशिवः। त्रिदशापितरः सिद्धा रक्षा रक्षांसि किन्नराः। साध्या विद्याधरा भूता मनुष्याः पशवगगाः। समुद्रा सरितः शैला भूतं भव्यं भवोद्भवः। साङ्ख्यं पातञ्जलं योग पुराणानि श्रुतिस्मृतिः। वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम्। वैखानसं भागवतं सात्वतं पाञ्जरात्रकम्। शैवं पाशुपथं कालमुखं भैरवशासनम्। शाक्तं वैनायकं सौरं जैनमार्गदसंहिता। सदसद्व्यक्तमव्यक्तं सचेतनमचेतनम्। बन्धो मोक्षः सुखं भोगो योगः सत्यमनुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा श्रौषड्वौषड्वषण्णमः। ज्ञानं विज्ञानमानन्दो बोधसंविच्चमो यमः। एक एकाक्षराधार एकाक्षरपरायणः। एकाग्रधीरेकवीरे एकानेकस्वरूपदृक् द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्वीपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिकः त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादि त्रिशक्तिशस्त्रिलोचनः चतुर्बाहुर्चतुर्दन्त चतुरात्मा चतुर्मुखः चतुर्विधोपायमय चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्ति परिवृत्तिप्रवर्तकः चतुर्थी पूजनप्रीत चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्य पञ्चकृत्यकृते पञ्चाधारः पञ्चवर्ण पञ्चाक्षरपरायणः पञ्चतालः पञ्चकर पञ्चप्रणवभावितः पञ्चब्रह्ममयस्फूर्ति पञ्चाभरणवारितः पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः षट्कोणपीड षट्चक्रधामा षड्ग्रन्थिभेदकः षडध्वध्वान्तविध्वंसी षडङ्गुलमहाहृतः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्तर्कदूर षट्कर्म निररः षड्रसाश्रयः सप्तपातालचरण सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुट सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखद सप्तर्षिगणमण्डितः सप्तच्छन्दोनिधिः सप्तहोता सप्तस्वराश्रयः सप्ताब्धिकेलिकासार सप्तमातृनिषेवितः सप्तच्छन्दो मोदमद सप्तच्छन्दो मखप्रभुः अष्टमूर्ति ध्येयमूर्ति अष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभू अष्टपत्राम्बुजासनः अष्टशक्तिसमृद्धश्री अष्टैश्वर्यप्रदायकः अष्टपीठोपपीठश्री अष्टमातृसमावृतः अष्टभैरवसेव्योष्ट वसुवन्द्योष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्ति अष्टद्रव्यः विप्रियः नवनागासनाध्यासे नवनिध्यनुशासिता नवद्वारपुराधारो नवाधारनिकेतनः नवनारायणस्तुत्यो नवदुर्गानिषेवितः नवनाथमहानाथो नवनागविभूषणः नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाश्राव्याभिविग्रहः एकादशादिभिरुद्रै स्तुत एकादशाक्षरः द्वादशोर्दण्डतोर्दण्ड द्वादशान्तनिकेतनः त्रयोदशाभिधा भिन्न विश्वे देवादिदैवतम् चतुर्दशेन्द्रवरद चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्य चतुर्दश जगत्प्रभुः साम पञ्चदश पञ्चदशी शीतांशु निर्मलः षोडशाधारनिलय षोडशस्वरमातृकः षोडशान्तपदावास षोडशेन्दुकलात्मकः कला सप्तदशे सप्तदशः सप्तदशाक्षरः। 18 द्वीपपते। 18 पुराणकृत्। 18 औषधे सृष्टे। 18 विधिस्मृतः। 18 लिपिव्यष्टे। समष्टिज्ञानकोविदः। 21 पुमानेक विंशत्यङ्गुलिपल्लवः। 24 तत्त्वात्मा 25 पूरुषः। 27 तारेश 27 योगकृत्। 32 भैरवाधीश 34 महाकृतः। 36 तत्त्वसम्भूति 38 कलातनुः। नमदेको न 50 मरुद्वर्गनिरर्गलः। 50 अक्षरश्रेणी 50 रुद्रविग्रहः। 50 विष्णुशक्तीश 50 मातृकालयः। 52 बभुश्रेणी 63 अक्षरसंश्रयः। 64 निर्णेता 64 कलानिधिः। 64 महासिद्धयोगिनी वृन्दवन्दितः। 68 महातीर्थक्षेत्रभैरवभावनः। 94 मन्द्रात्मा 96 प्रभुः। शतानन्दः शतधृते शतपत्रायते क्षणः। शतानीकः शतमघ शतधारावरायुधः। सहस्रपत्रनिलय सहस्रफणभूषणः। सहस्रशीर्षा पुरुष सहस्राक्षः सहस्रपाद। सहस्रनाम संस्तुत्य सहस्राक्षबलापहः। 10 सहस्रफणभृत् फणिराजकृतासनः। 88 सहस्राद्य महर्षिस्तोत्रयन्त्रितः। लक्षाधीशप्रियाधार लक्षाधारमनोमयः। 4 लक्षजभप्रीत 4 लक्षप्रकाशितः। 84 लक्षाणां जीवानां देहसंस्थितः। कोटिसूर्यप्रतीकाश कोटिचन्द्रांशु निर्मलः। शिवा भवाद्युष्टकोटि विनायकधुरन्धरः। 7 कोटि महामन्त्र मन्त्रितावयवद्युतिः। 33 कोटिसुरश्रेणी प्रणतपादुकः। अनन्दनामानन्दश्री अनन्दानन्दसौख्यदः। इति श्रीगणेशसहस्रनामस्तोत्रं सम्पूर्णम्।